षष्ठोऽध्यायः धूम्रलोचनवधः ध्यानम् ॐ नागाधीश्वरविष्टरां फणिफणोत्तं दिवाकरनिभान् दिवाकरनिभान्नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकराञ्चन्द्राद्धचूडां पराम् सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये ऋषिरुवाच इत्याकर्ण्यवचो देव्या स मर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य सक्रोद्धप्राह सक्रोद्धप्राहदैत्यानामधिपन् धूम्रलोचनम् हेद्धूम्रलोचनाशुत्वं स्वसैन्यपरिवारितः सामानयबलाद्दुष्टाङ्केशाकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्योद्धूम्रलोचनः ऋतषष्ट्या सहस्राणामसुराणां द्रुतै ययौ स दृष्ट्वा तान्ततो देवीन्तु हि नाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलमान् बलसंवृतः बलान्नयसि नयसि ततः किं ते ऋषिरुवाच ऋषिर्वाच इत्युक्तसोऽभ्यद्धावत्तामसुरोद्धूम्रलोचनः हुङ्कारेणैव तं भस्मसा चकार का ततः

आक्रांत्या क्रांत्या चा धरेणां यां जग्घान सम महासुराणा तथा तलप्रहारेण शिरां सिकृतवान पृथक विच्छिन्न बाहु शिरसक्रतास्तेन तथा परे पापौ चरुधीरं कोष्ठा धन्येषां धुतकेसरह क्षणेन तद्बलं सर्वं क्षयन् क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोऽपि न श्रुत्वा देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नन् देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भप्रस्फुरिताद्धरः आज्ञापयामासचतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयताल्लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः युधि तदा शेषा युद्धैर्सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्धा गृहीत्वा तामथां इति श्री मार्कण्डेय पुराणे सावर्णिके मन्मन्त्रे श्री देवी महात्म्ये धूम्रलोचन नाम शश ठध्याय जय दुर्गे जय दुर्गे जय जय दुर्गे जय दुर्गे जय दुर्गे जय जय दुर्गे जय दुर्गे जय जय दुर्गे